प्राणायाम विनियोगः। ओम ब्रह्मभूर्भुवस्वर मम प्रातः समस्त दुर्दक्षय द्वारा श्री परमेश्वर उद्देश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शुभमुहूर्ते श्रीमहाविष्णुराज्ञावर्तमानस्य अद्य ब्रह्मणादेवार्धे श्वेतवराकल्पे वैवस्वतमन्वन्तरे कलियुगे विष्णुपादे जम्बूद्वीपे भरतवर्ष भरतखण्डे मेरोडदक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णगोदावर्यार्मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुशरणसन्निधौ अस्तु नृत्तमाव्यवहारकचान्दमानेन स्वस्ति श्री विश्वावतरामसंवत्सरे दक्षिणायने हेमन्तऋतौ पुष्यमासे शुक्लपक्षे शुभतिथौ शुभाद्रिशुभनक्षत्रे शुभयोगे शुभकर्म एवं अनुष्ठायां शुभतिथौ अस्य देवानस्य गोत्रोद्भवस्य कौण्डिन्यगोत्रोद्भवस्य नारायणचक्रवर्तिनाथस्य ललितनाथस्य पुष्यमे नक्षत्रदत्तस्य सायगणनाथस्य रोहिणी नक्षत्रस्य वीरदुर्गानाथस्य स्वाति नक्षत्रस्य नागश्रीविद्यानाथस्य विशाखनक्षत्रस्य सायचरणाथयस्य शतीशा नक्षत्रस्य साय वेङ्कटसारिकनाथयस्य सहकुटुम्बस्य भार्गवसगोत्रोद्भवस्य रवीन्द्रनाथयस्य शैलजानाथयस्य श्रीधरनाथयस्य श्रीधरनाथयस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रमेशकुमारनाथयस्य उषानाथयस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य धीरजकुमारनाथयस्य दीप्तिनाथयस्य श्रीवचनाथयस्य श्रीश्रेष्ठनाथयस्य सहकुटुम्बस्य वसुनेलगोत्रोद्भवस्य राजरेड्यानाथयस्य सरितानाथयस्य दिव्यानाथयस्य देवजनाथयस्य सहकुटुम्बस्य गुरुबालगोत्रोद्भवस्य रामलिङ्गारेड्यानाथयस्य शारदारेड्यानाथयस्य ऋतिकारेड्यानाथयस्य दीक्षिकारेड्यानाथयस्य सहकुटुम्बस्य एरोकगोत्रोद्भवस्य तिरुपतिरेड्डिनाथयस्य मञ्जुलानाथयस्य श्रीनिधिरेड्डिनाथयस्य श्रीशान्तरेड्डिनाथयस्य सहकुटुम्बस्य उत्कालगोत्रोद्भवस्य वेङ्कटहनुमन्तरागुप्तानाथयस्य पार्वतीदेवीनाथयस्य अविनाशनाथयस्य अनिरुद्धनाथयस्य सहकुटुम्बस्य उदनलगोत्रोद्भवस्य इन्द्रारेड्डिनाथयस्य प्रशान्तिनाथयस्य साईनरसिंहरेड्डिनाथयस्य कमलकान्तरेड्डिनाथयस्य सहकुटुम्बस्य कामलगोत्रोद्भवस्य राघवेन्द्ररेड्डिनाथयस्य मञ्जुभार्गवीनाथयस्य अञ्जनारेड्डिनाथयस्य सञ्जनरेड्डिनाथयस्य सहकुटुम्बस्य रेचलगोत्रोद्भवस्य सुरेन्द्ररेड्डिनाथयस्य देविकानाथयस्य श्रीकरेड्डिनाथयस्य मनसुखरेड्डिनाथयस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य चन्द्रमौलिनाथयस्य श्रीवाणिमल्लिकानाथयस्य साई विश्वनाथदावल्यनाथयस्य निभिरानाथयस्य साई शरण्यानाथयस्य मोहननाथयस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रेणुकाभाईनाथयस्य आनन्द सिंहनाथयस्य निहारिकावर्वितनाथयस्य वैभवनाथयस्य सुरेन्द्रनाथयस्य अनन्त सिंहनाथयस्य सहकुटुम्बस्य सुभिक्षऋषिगोत्रोद्भवस्य रामचन्द्रनाथयस्य गीतानाथयस्य प्रवीणनाथयस्य सुनीतानाथयस्य कार्तिकेयनाथयस्य कल्याणरामनाथयस्य सहकुटुम्बस्य तिरुचर्लगोत्रोद्भवस्य रमेशनाथयस्य श्रीवाणीनाथयस्य अपर्णनाथयस्य भव्यनाथयस्य विशालाक्षिनाथयस्य सहकुटुम्बस्य पैरिवालगोत्रोद्भवस्य वेणुगोपालरेड्डिनाथयस्य रमादेवीनाथयस्य मनीषरेड्डिनाथयस्य मेधश्रीनाथयस्य सहकुटुम्बस्य वेणुगोलगोत्रोद्भवस्य अमरेन्द्रनाथयस्य पद्मावतिनाथयस्य प्रतिभानाथयस्य सहकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य आयुषमहेन्द्रगौडनाथयस्य बिन्दुसुभाषनाथयस्य महातेजस्वीनाथयस्य श्री ऋषिकेशदत्तानाथयस्य सहकुटुम्बस्य वार्धनगोत्रोद्भवस्य रविरामकृष्णशर्मनाथयस्य रमादेवीनाथयस्य साई कौशिकशर्मनाथयस्य साई कीर्तनाथयस्य सहकुटुम्बस्य हरिदासगोत्रोद्भवस्य विश्वनाथजयशङ्करनाथयस्य गिरिजानाथयस्य वेङ्कटविश्वेश्वरनाथयस्य श्रीवर्णनाथयस्य शिवशङ्करनाथयस्य विद्यारण्यनाथयस्य भानुविनायकनाथयस्य शिरीशानाथयस्य वेदश्रीमौतिकनाथयस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य राजशेखरनाथयस्य कृष्णमानाथयस्य शशाङ्कनाथयस्य षण्मुखकीर्तिनाथयस्य सहकुटुम्बस्य। मुकनेलगोत्रभवस्य लक्ष्मी नरसिंहरेड्डस्य पल्लवीनाथयस्य सायणमोग्रहस्य भद्रविशरण्यस्य रामरण्यधयस्य सहकुटुम्बस्य कुम्भगोत्रभवस्य शपतेजगौड्नाथयस्य लक्ष्मीप्रसन्ननाथयस्य सहकुटुम्बस्य आत्रेयऋषिगोत्रभवस्य रविकरण्नाथयस्य राधश्रीनाथयस्य यदांशनाथयस्य यशवन्तनाथयस्य सहकुटुम्बस्य यशवन्तनाथयस्य सत्यमनाथयस्य सहकुटुम्बस्य वामनगोत्रभवस्य कवितानाथयस्य रवीन्द्ररेड्डिनाथयस्य सुशान्तरेड्डिनाथयस्य स्फूर्तिरेड्डिनाथयस्य सहकुटुम्बस्य हरिदसगोत्रभवस्य परब्रह्मणाथयस्य जयप्रधानाथयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रभवस्य रामकृष्णनाथयस्य शिरीषनाथयस्य सहकुटुम्बस्य अगस्त्यमहर्षिगोत्रभवस्य सत्यनारायणनाथयस्य सुवर्णनाथयस्य यशवन्तनाथयस्य चन्द्रमनाथयस्य सहकुटुम्बस्य पञ्चवर्षगोत्रभवस्य सन्तोषनाथयस्य श्रीवाणिनाथयस्य आर्यनाथयस्य सहकुटुम्बस्य भरद्वाजगोत्रभवस्य जगदीशचन्द्रनाथयस्य राजलक्ष्मीनाथयस्य रोहिणीनक्षत्रस्य अभिषेकनाथयस्य मघानक्षत्रस्य बम्बानक्षत्रस्य श्रियानाथयस्य धनिष्ठानक्षत्रस्य आर्यनाथयस्य सहकुटुम्बस्य श्रीवत्सगोत्रभवस्य शैलेशनाथयस्य अनुषानाथयस्य सहकुटुम्बस्य जम्बिगोत्रभवस्य सञ्जीवराजनाथयस्य बाबुलमनोधयस्य सञ्जीवराजनाथयस्य रेणुकानाथयस्य अभिरामसञ्जयनाथयस्य विश्वेदेवसञ्जयनाथयस्य सहकुटुम्बस्य इल्लन्दलगोत्रभवस्य कमलाकरनाथयस्य तुलसीदेवनाथयस्य सृजनालक्ष्मीनाथयस्य ऋतिकानाथयस्य सहकुटुम्बस्य पैरपालगोत्रभवस्य काव्यारिणाथयस्य सतीशरेड्डिनाथयस्य सहकुटुम्बस्य गुडिपालगोत्रभवस्य सुधाकरणाथयस्य भारतमनाथयस्य सहकुटुम्बस्य बोडागोत्रभवस्य गोवर्धनाथयस्य चन्द्रनाथयस्य सान्वीनाथयस्य सौम्यसायनाथयस्य सञ्जयनाथयस्य सहकुटुम्बस्य कौण्डलगोत्रभवस्य शिवप्रसादनाथयस्य नागरत्ननाथयस्य प्रह्लादनाथयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रभवस्य सीतामहालक्ष्मीनाथयस्य लक्ष्मीनारायणशास्त्रीनाथयस्य कामेश्वरनाथयस्य अच्युतरामकृष्णनाथयस्य सहकुटुम्बस्य इरुगलगोत्रभवस्य साहित्यरेड्डिनाथयस्य अञ्जन् रेड्डिनाथयस्य स्वर्णलतानाथयस्य सहकुटुम्बस्य भैरवालगोत्रभवस्य सुमन्तरेड्डिनाथयस्य साहित्यरेड्डिनाथयस्य श्रीदिक्नाथयस्य अभिनरेड्डिनाथयस्य सहकुटुम्बस्य गुणलगोत्रभवस्य पुरुषोत्तमनाथयस्य सुकन्यानाथयस्य सहकुटुम्बस्य पलपालगोत्रभवस्य सुधाकरणाथयस्य अरविन्दनाथयस्य अर्जुननाथयस्य सोहन्नाथयस्य निशान्तनाथयस्य सहकुटुम्बस्य एतद्लगोत्रभवस्य दयाकरनाथयस्य हेमलतनाथयस्य सहकुटुम्बस्य यादवगोत्रभवस्य अनिलरेड्डिनाथयस्य अर्जुननाथयस्य अर्चनानाथयस्य श्रीजागौरीनाथयस्य राहुलनाथयस्य सहकुटुम्बस्य कौशिकगोत्रभवस्य निरञ्जनदेशानाथयस्य सहकुटुम्बस्य पाण्डवलगोत्रभवस्य शिवनाथयस्य नागराणीनाथयस्य सन्दीपञ्जयनाथयस्य महंसनाथस्य सहकुटुम्बस्य तिरुकनलगोत्रभवस्य जगन्मोहननाथयस्य कवितानाथयस्य राजेश्वरनाथयस्य सिद्धिकानाथयस्य सहकुटुम्बस्य चण्डेयगोत्रभवस्य बालामणिनाथयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रभवस्य रविनाथयस्य सुनीतनाथयस्य भव्यतेजनाथयस्य सहकुटुम्बस्य पाण्डवगोत्रभवस्य लिङ्गजनाथयस्य रेणुकानाथयस्य राजुनाथयस्य अनुषानाथयस्य शरत्कुमारनाथयस्य सहकुटुम्बस्य कौशपसगोत्रभवस्य रमणमूर्तिनाथयस्य अरुणश्रीनाथयस्य माधवीनाथयस्य प्रशान्तनाथयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रभवस्य वेङ्कटेशगौडनाथयस्य सन्तोषनाथयस्य निहालगौडनाथयस्य निशान्तगौडनाथयस्य सहकुटुम्बस्य। सहकुटुम्बस्य षड्ऋषिगोत्रोद्भवस्य वेङ्कटेशनाथस्य चन्द्रकलानाथस्य राजेशनाथस्य सुरेशनाथस्य राकेशनाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य प्रवीणकुमारनाथस्य उषानाथस्य दुर्गाप्रसाददेशपाण्डनाथस्य अनयदेशपाण्डनाथस्य सहकुटुम्बस्य भगवत्सृषुगोत्रोद्भवस्य सत्यनारायणनाथस्य इन्दिरानाथस्य साईकुमारनाथस्य मानसनाथस्य सहकुटुम्बस्य पेन्नुकलगोत्रोद्भवस्य श्यामसुन्दरनाथस्य पेन्नुकलगोत्रोद्भवस्य श्यामसुन्दरनाथस्य दिव्यनाथस्य साईसहस्रनाथस्य सहकुटुम्बस्य उच्छसगोत्रोद्भवस्य वेङ्कटनरसिंहपरिप्रसादनाथस्य लक्ष्मीकामेश्वरनाथस्य श्रीनिवासमूर्तिनाथस्य सहकुटुम्बस्य क्षेमसहितस्य वीरवजमहदैश्वर्य हृदयसन्दर्भसकव्यमोक्ष चतुर्विधफलपुरुषार्थार्थं श्री सर्वगोत्रोद्भवस्य माधुरीनाथस्य इन्दिरानाथस्य महानाथस्य सहकुटुम्बस्य क्षेमसहितस्य वीरवजमहदैश्वर्य हृदयस्तुवाहार वंशाभिवृद्ध्यर्थोन्नत आयुरारोग्यदावसिद्ध्यर्थोन्नत विद्याप्राप्त्यर्थोन्नत उद्योगप्राप्त्यर्थं श्री सदाशिवदेवतानुग्रहप्रसाद्यर्थं श्री सदाशिवदेवताभ्यो नमः। यजमानस्य सहकुटुम्बानां समस्तशत्रुबाधानिवारपरिहारत्यर्थं यजमानस्य जन्मदिनसन्दर्भेण अनुग्रह श्री सीतारामचन्द्रस्वामितानुग्रहप्रसाद्यर्थं श्री विघ्नेश्वरस्वामितानुग्रहप्रसाद्यर्थं श्री विघ्नेश्वरस्वामिताभ्यो नमः। प्रातःकालेन ध्यानावाह श्री सदाशिवदेवताभ्यो नमः। प्रातःकालेन ध्यानावाहन षोडशोपचारपूजाभिषेक पञ्चामृताभिषेकनाख्यं सहितं श्री सदा श्री विघ्नेश्वरः औषधीर्मतः तस्मान् नमो शिक्षादर्भः आपादिने श्री विघ्नेश्वरस्वामिताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि तथा पञ्चामृतस्नानम्। ॐ आप्याय स्वसमेते विश्वतस्सामोष्णीयं पवावाचसदते श्री विघ्नेश्वरस्वामिताभ्यो क्षीरेण स्नापयामि। ॐ दक्षयोरारुणेमहे गातुमिघ्नाय गातुमिघ्नपते देवी सहस्रस्रः तस्तिर्मानुषेभ्यः ऊर्ध्वन्तिकाभवेषजं छन्नो अस्तु दिवपते चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षावर्षः सहस्राक्ष सहस्रवाद स्वभौमविश्वता अत्यतिष्ठशाङ्कुलं वर्ष एवेदकं सर्वं यद्भोधं सभूयः उदामरत्वस्येषाणः यदन्नेनादिरोहति एतावानस्य महिमा तदध्यायाकुष्ठपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽथे पुरुषः पादोऽस्येह भवात्मनः तदा विश्वं निक्रामतो शासनानशने अभि तस्माद्वराजयत राजधिपुरुषः तदा अत्यर्चित पश्चाद्भूमिमथावरः यत्पुरुषेण विश्वाः देवाय गौतमदा सन्तो अस्यासि राजीवः ग्रीष्मधमशरथभिः सप्तास्य सन्फलधयः सप्तसमितः देवाय यज्ञं तन्वानाः अवध्यं पुरुषं वशं तयज्ञमरेः प्रोक्षन्न पुरुषं जातमङ्कितः तेन देवाय श्राध्यारुषश्री तस्मात् यज्ञात्सरोतः अमृतमुषदाज्यम् अशोकस्ताकुस्य क्रियावयव्यानो आरण्याङ्काम्याशये तस्मात् यज्ञात्सरोतः रसामारिज्ञरे छन्दांशज्ञरे तस्मादो यद्रसस्पाददायत तस्मादश्वा अजायन्त एके च भयात्वा गावो हरिगिरे यस्मादो तस्मात् जाता जावयः यत्पुरुषकृतः विभागकल्पेन भङ्ग्यमस्य को बाहुः कावो रूपादा उच्यते ब्राह्मणो अस्तिमुखमासीत् बाहुराजन्यः ऊर्ध्वस्य यद्वैश्यः पद्भ्यागुरुषो दुरो अजायत चन्द्रमा मनसो जातः चक्ष सूर्य अजायत खादन्द्रश्च अग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षं श्रीकृष्णोभ्यो समर्थ पद्भ्यां भवर्ध श्रोत्र आदौ उभालोकामकल्पयन् वेदाहमेदं वृषं भान्तम् आदित्यमन्नसहस्तवारे सर्वाणि रूपाणि नामान् कृत्वा विविधवेदास्ते धाता। नीराजनान्तरं गोत्रभवस्य क्षरगोत्रभवस्य तैङ्ग्राल वेङ्कटनरसिंहपरिप्रसादनाथयस्य तैङ्ग्राल लक्ष्मीकामेश्वरनाथयस्य तैङ्ग्राल श्रीनिवासमूर्तिनाथयमूर्तिनाथयस्य सह कुटुम्बस्य यजमानस्य जन्मदिनसन्दर्भेण श्री सदाशिवदेवता अनुग्रहप्रसादध्यर्थं श्री। पञ्चमुखाञ्जनेय स्वामी प्रसादसिद्ध्यर्थं श्री महालक्ष्मी देवतानुग्रह प्रसादसिद्ध्यर्थं श्री सुब्रह्मण्येश्वर स्वामी देवतानुग्रह प्रसादसिद्ध्यर्थं श्री विघ्नेश्वर देवतानुग्रह प्रसादसिद्ध्यर्थं श्री सदाशिव देवताभ्यो नमः। प्रातःकालेन ध्यानावाहन षोडशपूजाय पञ्चामृताभिषेचनाख्यं करिष्ये। सद्यजातमेव नमः इत्यासनं भवे भवेन इति पाद्यमतिभवमित्यादिकं भवद्भवाय नमः इत्यागमनं वामदेवाय नमः स्नानम्। ॐ आपोहिष्ठामयोभवस्थानौ महेरणशे योगवशवरसस्य भाग्यध्यानः उषधीरो मातरः तस्मारङ्गो चक्षुरनुः आपोदमेधा जनः। श्री सदाशिवदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि। अथ पञ्चामृतस्नानम्। ॐ आप्यय स्वसमेतते विशतः वृष्णीयं भवावाजसदने श्री सदाशिवदेवताभ्यो क्षीरं स्नापयामि। नमस्ते उत्तरमन्यपदशभ्यो नमः। नमस्ते धर्मणे नमः। यादृशवाशुभेदकः शिवाशरभ्य याद्यदोदनो रोरामापकाशिनी तानसर्वश्रुतमयागिविशन्ताभिजागरीः याभिषेकभगवानादतु अध्यभवद्भक्ताफलवदेव्यभिषेकम् अहेति सर्वानुमति सर्वाभिधान्यः अतोस्ताम्बुरनुतभुस्समङ्गः ये सेवागुरुद्राभिदर्शिदासो लव्योसपतिनीलजीवाविलोकः उदयनं गोपालधार्यः उदयनं विश्वाभूतानुष्ठवड्याकरः तेभ्यः कर्मः सर्वं याक्षदेहस्थेषु अपरात भगवो वा अवदत्यसहस्राक्ष अनशन्नस्येष अपरसंशक्तिः यादेहदेविष्वक्ते भूते धर्मः तया अस्मान् विश्वदष्टपरपुजा नमस्ते स्वयं भाभ्यावदे नमः बाहभ्यां परिदेहं अथो कालाय कालाद्य रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्रीमन्महादेवाय नमः। वैरण्यभावसेन्याय मोक्षेभ्यो नमः। सस्मिन्दादेवती रामये नमः। नमः पुरुषाय व्याधनेन नमः नमः सर्वान् दुर्लोकेश्वर नमः। श्रीगन्धाय नमः। शिवा प्रिया नमः। प्राय।